प्रज्ञा विद्या बुद्धिं श्रियं बलं आयुष्यं तेजो आरोग्यं देहि मे अव्यवाहन नमस्ते गारः पत्याय नमस्ते दक्षिण आग्नये नमः आवाह नीयाय यज्ञेशाय नमो नमः वासनात् विश्व रूपस्य वासितं लोक पंचकं सर्वभूत निवासोषि यज्ञेशाय नमो नमः कांड द्वयूप पाद्याय कर्म ब्रह्म स्वरूपिणी स्वर्गाप अपवर्गरूपाय यज्ञेशाय नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति सिद्धिता या देवी सर्वभूतेषु विष्णुमायेति सिद्धिता या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता या देवी सर्वभूतेषु मातृरूपेण संस्थिता या देवी सर्वभूतेषु मातृरूपेण संस्थिता या देवी सर्वभूतेषु मातृरूपेण संस्थिता या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता या देवी सर्वभूतेषु चण्डीरूपेण संस्थिता या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमो नमः। सप्तहोत्रा सप्तधर्मप्रियाणि सप्तयोनिर्नप्रणेति सकृणेति स्वाहा। पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अतो इयं वै पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। पूर्णाहुतिप्रक्षेपणमुहूर्तस्तु मुहूर्तस्तु बेल कोट्टंడి एतस्सु मुहूर्तकालेन सूर्यादिनारायणः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्धा आचमनीयां समर्पयामि तत् शुद्धोदकस्नानां समर्पयामि स्नानाः वस्त्रयुद्धम् రామాయణంలో పెడికల్ పెట్టేట్టు అమ్మా కాయం తినమంటావు పండుగ ఓం శంచ ఓం అవ్యస్త్ర ఆసునాం वस्त्राधिपति अक्षतान् समर्पयामि यज्ञामिदाधिपति अक्षतान् समर्पयामि श्रीचन्दनान् परिकल्पयामि हरिद्रालेपनान् समर्पयामि कुङ्कुमात् पूजयामि अग्नये नमः बुधवहाय नमः बुधासने नमः कृष्णवर्त्मने नमः देवमुखाय नमः ज्वलजिह्वाय नमः वैश्वानराय नमः जातवेदसे नमो नमस्या नमः धूपदीपानन्तरं तद्